सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। मोक्षस्य कः मार्गः? कदाचित् कश्चन गुरुः जनान् अबोधयत्, एतत् जगत् माया, इतः मुक्तिप्राप्तिः अस्माकं जीवनलक्ष्यं स्यात् इति। तस्य प्रबोधनस्य अनन्तरं कश्चन ज्येष्ठः आगत्य अवदत्, श्रीमन्, मया अपि मुक्तिः प्राप्तव्या, किन्तु तत् कथम् इति न जानामि। कृपया मुक्तिप्राप्तिमार्गः ज्ञाप्यताम् इति। तदा गुरुः मन्दहासं प्रदर्श्य पार्श्वस्थं शिष्यम् असूचयत्, एकं नारिकेलफलम् आनय इति। शिष्यः नारिकेलफलम् आनीय अयच्छत्। तत् तस्मै मुक्तिप्राप्तिच्छवे ज्येष्ठाय दत्त्वा, अस्य अन्तःसारः मया इष्यते, स च अखण्डः स्यात्, आवरणे संलग्नः अपि न भवेत् इति अवदत्। तत् कथं शक्येत? भञ्जनं विना अन्तःसारः कथं प्राप्तुं शक्येत? नारिकेले भञ्जिते सारः अपि भञ्जितः स्यात् एव इति अवदत् ज्येष्ठः। अस्तु नाम, एतत् गृहं नीत्वा पूजागृहे स्थाप्यताम्। मासचतुष्टयानन्तरम् अहं पुनः अत्र आगमिष्यामि, तदा एतत् आनीयताम् इति। मासचतुष्टयम् अतीतं। गुरुः तं ग्रामं पुनरपि आगतवान्। ज्येष्ठः नारिकेलफलम् आनीय भक्त्या गुरोः पुरतः स्थापितवान्। गुरुः अवदत्, एतत् भञ्जय इति। ज्येष्ठेन नारिकेलफलं भञ्जितम्। ततः गोलाकारेण स्थितः अखण्डः शुष्कनारिकेलभागः प्राप्तः। तदा गुरुः अवदत्, अखण्डः, आवरणे असंलग्नः, नारिकेलभागः प्राप्तः एव ननु? एतत् प्राप्तुं न शक्यते इति उक्तम् आसीत् भवता। इदानीं तु नारिकेलं शुष्कम् अस्ति, अतः भवदुक्तक्रमेण सारभागं प्राप्तुं शक्यम् अभवत् इति अवदत् ज्येष्ठः। तदा गुरुः हसन् अवदत्, मानवजीवनमपि एवमेव। आशाव्यामोहादयः यावत् अस्मदन्तः स्युः तावत् प्रापञ्चिकबन्धनं स्यातेव। अतः अन्तर्मुखतां प्राप्य आशादित्यागाय निरन्तरः श्रमः करणीयः। आशादिबन्धमोक्षतः जीवनं बाह्यसम्पर्कहीनं भविष्यति। एतदेव मोक्षं प्राप्तुं प्राथमिकं सोपानम्। आशाबाहुल्यं क्रमशः न्यूनीकृतं चेत्, क्षणिकलाभचिन्ता अपगच्छेत्, तदा जीवने विकासः स्यात् इति।